संकष्टहरणं गणेशाष्टकम्। ॐ ॐ ओंकाररूपं त्रयहमीति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेज सिन्दूरमूर्तिं योगीन्द्रैर्वं हरेन्द्रेः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भीतो व्याप्तं चिन्तयन्ति बं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रां दलितरिपुवलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वा निषेव्यं धं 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 धारयन्तं धनदमतिगियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदनिल्लोल मत्तालिमालं ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रियन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लों लों लोङ्कारमाद्यं प्रणवमिव पद्ममन्त्रमुक्तावलीनां शुद्धं विगणेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 दामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यं भयन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं ह्युरसि च विलस्त सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेस्तठठठ सहितेः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणितमहिमधारमीशं प्रपद्ये पूर्वं पीठं त्रिकोणं तदुपरि चिरं षट्कपत्रं पवित्रं यस्योदर्भं शुद्धरेखा वसुदलं कमलं वास्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वाङ्गस्तकं षडस्त्रे अष्टो शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टश्चाष्टकं च धर्माध्यष्टो प्रसिद्धा दशदिशि विदिता वाध्वज्जाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यमोदकानां स्तुतियुतविलसद गीतवादित्रनादेः राजानसतस्य भृत्या इव युवतिकुलं दासवत सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता शयति च सदनं किङ्करः सर्वलोकाः पुत्रः पुत्र्यः स्वपित्रारणभुवि विजये धूतवादेऽपि वीरो यस्येष्टो विघ्नराजो निवसति हृदये भक्तिभागयस्य रुद्रः।